विराटिति विराट् छन्दसा ज्योतिः ज्योतिर्ज्योतिः ज्योतिरेव एव पुरस्तात् पुरस्तात् धत्ते धत्ते तस्मात् तस्मात् पुरस्तात् पुरस्तात् ज्योतिः उपास्महे आस्महे छन्दागुंसि छन्दागुंसि पशुषु पशुष्वाजिम् आजिमयुः अयुस्तान् तान् बृहति बृहत्युत् उदजयत् अजयत् तस्मात् तस्मात् बार्हताः बार्हताः पशवः पशव उच्यन्ते उच्यन्ते मा छन्दः छन्द इति दक्षिणतः दक्षिणत उपदधाति दधाति तस्मात् तस्मात् दक्षिणावृतः दक्षिणावृतो मासाः दक्षिणावृत इति दक्षिणावृतः मासाः पृथिवी पृथिवी छन्दः छन्द इति पश्चात् पश्चात् प्रतिष्ठित्यै प्रतिष्ठित्या अग्निः प्रतिष्ठित्या इति प्रतिष्ठित्यै अग्निर्देवता देवतेति इत्युत्तरतः उत्तरत ओजः उत्तरत इत्युत्तरतः ओजो वै वा अग्निः अग्निरोजः ओज एवोत्तरतः उत्तरतो धत्ते उत्तरत इत्युत्तरतः धत्ते तस्मात् तस्मादुत्तरतोऽभिप्रयायी उत्तरतोऽभिप्रयायी जयति उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति षट्त्रिगुंशत् षट्त्रिगुंशत्सम् षट्त्रिगुंशदिति षट् त्रिगुंशत् सम्पद्यन्ते पद्यन्ते षट्त्रिगुंशदक्षरा षट्त्रिगुंशदक्षरा बृहती षट्त्रिगुंशदक्षरेति षट्त्रिगुंशत् अक्षराः बृहती बार्हताः बार्हताः पशवः पशवो बृहत्या बृहत्यैव एवास्मै अस्मै पशूनव अवरुन्धे रुन्धे बृहती बृहती छन्दसा छन्दसा स्वराज्यम् स्वराज्यम् परि स्वराज्यमिति स्वराज्यम् पर्याय इयाय यस्यैताः वेदा उपधीयन्ते उपधीयन्ते गच्छति उपधीयन्त इत्युपधीयन्ते गच्छति स्वराज्यम् स्वराज्यम् सप्त स्वराज्यमिति स्वराज्यम् सप्त बालखिल्याः बालखिल्याः पुरस्तात् बालखिल्याः पुरस्तादुपदधाति दधाति सप्त सप्त पश्चात् सप्त वै शीर्षण्याः प्राणाः प्राणाद्वौ प्राणा इति प्राणाः वाववाञ्चौ अवाञ्चौ प्राणानाम् सवीर्यत्वाय प्राणानामिति प्राणानाम् सवीर्यत्वाय मूर्धा सवीर्यत्वायेति सवीर्यत्वाय मूर्धासि असिराट् राडिति इति पुरस्तादुपदधाति दधाति यन्त्रीराट् राडिति इति पश्चात् प्राणानेव प्राणानिति प्राणान् एवास्मै अस्मै
समीचः समीचो दधाति दधातीति दधाति एवा वै वै यद्यज्ञे यज्ञे कुर्वत अकुर्वत तदसुराः असुरा अकुर्वत अकुर्वत ते देवाः देवा एताः एता अक्ष्णया स्तोमीयाः अक्ष्णया स्तोमीया अपश्यन् अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अपश्यन्ताः ता अन्यथा अन्यथानूच्य अनूच्यान्यथा अनूच्येत्यनूच्य अन्यथोप उपादधत अदधत तदसुराः असुरान् नान्ववायन् अन्ववायन् ततः अन्ववायन्नित्यनोऽवायन् ततो देवाः देवा अभवन् अभवन् परासुराः असुरा यदक्ष्णया स्तोमीयाः अक्ष्णया स्तोमीया अन्यथा अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अन्यथानूच्य अनूच्यान्यथा अनूच्येत्यनूच्य अन्यथोपदधाति उपदधाति भ्रातृव्याभिभूत्यै उपदधातीत्युपदधाति भ्रातृव्याभिभूत्यै भवति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवत्यात्मना आत्मना परास्य अस्य भ्रातृव्यः भ्रातृव्यो भवति भवत्याशुः आशुस्त्रिवृत् त्रिवृदिति त्रिवृदिति त्रिवृत् इति पुरस्तात् पुरस्तादुप उपदधाति दधाति यज्ञमुखम् यज्ञमुखम् वै यज्ञमुखमिति यज्ञमुखम् वै त्रिवृत् त्रिवृद्यज्ञमुखम् त्रिवृदिति त्रिवृत् यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम् एव पुरस्तात् पुरस्ताद्वि वियादयति यादयति व्योम व्योम सप्तदशः व्योमे दिवि ओम सप्तदश इति सप्तदशः इति दक्षिणतः दक्षिणतोऽन्नम् अन्नम् वै वै व्योम व्योमान्नम् व्योमे दिवि ओम अन्नगुम् सप्तदशः सप्तदशोऽन्नम् सप्तदश इति सप्तदशः अन्नमेव एव दक्षिणतः दक्षिणतो धत्ते धत्ते तस्मात् तस्मात् दक्षिणेन दक्षिणेनान्नम् अन्नमद्यते अद्यते धरुणः धरुण एकविपुंशः एकविपुंश इति एकविपुंश इत्येकविपुंशः इति पश्चात् पश्चात् प्रतिष्ठा प्रतिष्ठा वै प्रतिष्ठेति प्रतिष्ठा वा एकविपुंशः एकविपुंशः प्रतिष्ठित्यै एकविपुंश इत्येकविपुंशः प्रतिष्ठित्यै भान्तः प्रतिष्ठित्यादिति प्रतिष्ठित्यै भान्तः पञ्चदशः पञ्चदश इति पञ्चदशः इत्युत्तरतः उत्तरत ओजः उत्तरत इत्युत्तरतः ओजो वै वै भान्तः भान्त ओजः ओजः पञ्चदशः पञ्चदश ओजः पञ्चदश इति पञ्चदशः ओज एव एवोत्तरतः उत्तरतो धत्ते उत्तरत इत्युत्तरतः धत्ते तस्मात् तस्मादुत्तरतोऽभिप्रयायी उत्तरतोऽभिप्रयायी जयति
उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति प्रदूर्तिः प्रदूर्तिरष्टादशः प्रदूर्तिरिति प्रदूर्तिः अष्टादश इति अष्टादश इत्यष्टादशः इति पुरस्ताद् पुरस्तादुप उपदधाति दधाति द्वौ द्वौ त्रिवृतौ त्रिवृतावभिपूर्वम् त्रिवृताविति त्रिवृतौ अभिपूर्वम् यज्ञमुखे अभिपूर्वमित्यभिपूर्वम् यज्ञमुखे यज्ञमुख इति यज्ञमुखे व्यातयति यातयत्यभिवर्तः अभिवर्तः स विगुंशः अभिवर्त इत्यभिवर्तः स विगुंश इति सा विगुंशः इति दक्षिणतः दक्षिणतोऽन्नम् अन्नम् वै वा अभिवर्तः अभिवर्तोऽन्नम् अभिवर्त इत्यभिवर्तः अन्नगुं स विगुंशः स विगुंशोऽन्नम् स विगुंश इति सा विगुंशः अन्नमेव एव दक्षिणतः दक्षिणतो धत्ते धत्ते तस्मात् दक्षिणेन दक्षिणेनान्नम् अन्नमद्यते अद्यते वर्चः वर्चो द्वाविगुंशः द्वाविगुंश इति पश्चात् पश्चाद्यत् यद्विगुंशतिः विगुंशतिर्द्वे द्वे तेन द्वे इति द्वे तेन विराजौ विराजौ यत् विराजाविति विराजौ यद्वे द्वे प्रतिष्ठा द्वे इति द्वे प्रतिष्ठा तेन प्रतिष्ठेति प्रतिष्ठा तेन विराजोः विराजोरेव विराजोरिति विराजोः एवाभिपूर्वम् अभिपूर्वमन्नाद्ये अभिपूर्वमित्यभिपूर्वम् अन्नाद्ये प्रति अन्नाद्य इत्यन्न अद्ये प्रतिष्ठति तिष्ठति तपः तपो नवदशः नवदश इति नवदशः इत्युत्तरतः उत्तरतस्तस्मात् उत्तरत इत्युत्तरतः तस्मात् सव्यः सव्यो हस्तयोः हस्तयोस्तपस्वितरः तपस्वितरो योनिः तपस्वितर इति तपस्वितरः योनिश्चतुर्विगुंशः चतुर्विगुंश इति चतुर्विगुंशः इति पुरस्ताद् पुरस्तादुप उपदधाति दधाति चतुर्विगुंशत्यक्षरा चतुर्विगुंशत्यक्षरा गायत्री चतुर्विगुंशत्यक्षरेति चतुर्विगुंशति अक्षराः गायत्री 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 यज्ञमुखम् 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 यज्ञमुखमिति यज्ञमुखम् यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद् पुरस्ताद्वि वियातयति यातयति गर्भाः गर्भाः पञ्चविगुंशः पञ्चविगुंश इति पञ्चविगुंशः इति दक्षिणतः दक्षिणतोऽन्नम् अन्नम् वै गर्भाः गर्भान्नम् अन्नम् पञ्चविगुंशः पञ्चविगुंशोऽन्नम् पञ्चविगुंश इति पञ्चविगुंशः अन्नमेव एव दक्षिणतः दक्षिणतो धत्ते धत्ते तस्मात् दक्षिणेन दक्षिणेनान्नम् अन्नमद्यते अद्यत ओजः
ओजस्त्रिणवः त्रिणव इति त्रीणवः इति पश्चादिमे इमे वै लोकास्त्रिणवः त्रिणव येषु त्रिणव इति त्रीणवः एव लोकेषु तिष्ठति सम्भरणस्त्रयो विपुंसः सम्भरण इति सम्भरणः त्रयो विपुंस इति त्रयः विपुंसः इत्युत्तरतः उत्तरतस्तस्मात् उत्तरत इत्युत्तरतः तस्मात् सव्यो हस्तयोः सम्भार्यतरः क्रतुः सम्भार्यतर इति सम्भार्यतरः क्रतुरेकत्रिपुंसः एकत्रिपुंस इति एकत्रिपुंस इत्येकत्रिपुंसः इति उपदधाति वाग्वै क्रतुः क्रतुर्यज्ञमुखम् यज्ञमुखमिति यज्ञमुखम् वाग्यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद्वियादयति ब्रध्नस्य विष्टपम् चतुस्त्रिपुंसः चतुस्त्रिपुंस इति चतुः त्रिपुंसः इति दक्षिणतोऽसौ असौ वै वा आदित्यो ब्रध्नस्य विष्टपम् चतुस्त्रिपुंसः चतुस्त्रिपुंसः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतो धत्ते तस्मात् दक्षिणोऽर्धः अर्धो ब्रह्मवर्चसिधरः प्रतिष्ठा ब्रह्मवर्चसिधर इति ब्रह्मवर्चसीधरः प्रतिष्ठात्रयस्त्रिपुंसः प्रतिष्ठेति प्रतिष्ठा त्रयस्त्रिपुंस इति त्रयः त्रिपुंसः इति पश्चात् प्रतिष्ठित्यै नागः प्रतिष्ठित्या इति प्रतिष्ठित्यै नागः षट्त्रिपुंसः षट्त्रिपुंस इति षट्त्रिपुंसः इत्युत्तरतः उत्तरतः सुवर्गः उत्तरत इत्युत्तरतः सुवर्गो वै सुवर्ग इति सुवहागः वै लोकः नागः सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यैः अग्नेर्भागः भागोऽसि असीति इति उपदधाति यज्ञमुखम् वै यज्ञमुखमिति यज्ञमुखम् वा अग्निर्यज्ञमुखम् दीक्षा यज्ञमुखमिति यज्ञमुखम् दीक्षा यज्ञमुखम् ब्रह्म यज्ञमुखमिति यज्ञमुखम् ब्रह्म यज्ञमुखमिति यज्ञमुखम् त्रिवृद्यज्ञमुखम् त्रिवृद् यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद्वियातयति नृचक्षसाम् भागः नृचक्षसामिति नृचक्षसाम्
धारोऽसि असीति इति दक्षिणतः दक्षिणतः शुश्रुवागुंसः शुश्रुवागुंसो वै ऋचक्षसः ऋचक्षसोऽन्नम् ऋचक्षस इति ऋचक्षसः अन्नम् धाता धाता जाताय जातायैव एवास्मै अस्मान्नम् अन्नमपि अपि दधाति दधाति तस्मात् तस्माज्जातः जातोऽन्नम् अन्नमत्ति अत्ति जनित्रम् जनित्रग्रस्पृतम् स्पृतकम् सप्तदशः सप्तदश स्तोमः सप्तदश इति सप्तदशः स्तोम इति इत्याह आहान्नम् अन्नम् वै जनित्रम् जनित्रमन्नम् अन्नकम् सप्तदशः सप्तदशोऽन्नम् सप्तदश इति सप्तदशः अन्नमेव एव दक्षिणतः दक्षिणतो धत्ते धत्ते तस्मात् तस्मात् दक्षिणेन दक्षिणेनान्नम् अन्नमद्यते अद्यते मित्रस्य भागः भागोऽसि असीति इति पश्चात् प्राणः प्राणो वै प्राण इति प्राणः वै मित्रः मित्रोऽपानः अपानो वरुणः अपान इत्यपानः वरुणः प्राणापानौ प्राणापानावेव प्राणापानाविति प्राण अपानौ एवास्मिन् अस्मिन् दधाति दधाति दिवः दिवो वृष्टिः वृष्टिर्वाताः वाताः स्पृताः स्पृता एकविंशः एकविंशः स्तोमः एकविंश इत्येकविंशः स्तोम इति इत्याह आह प्रतिष्ठा प्रतिष्ठा वै प्रतिष्ठेति प्रतिष्ठा वा एकविंशः एकविंशः प्रतिष्ठेत्यै एकविंश इत्येकविंशः प्रतिष्ठेत्या इन्द्रस्य प्रतिष्ठेत्या इति प्रतिष्ठित्यै इन्द्रस्य भागः भागोऽसि असीति इत्युत्तरतः उत्तरत ओजः उत्तरत इत्युत्तरतः ओजो वै वा इन्द्रः इन्द्र ओजः ओजो विष्णुः विष्णुरोजः ओजः क्षत्रम् क्षत्रमोजः ओजः पञ्चदशः पञ्चदश ओजः पञ्चदश इति पञ्चदशः ओज एवोत्तरतः उत्तरतो धत्ते तत्तरत इत्युत्तरतः धत्ते तस्मात् तस्मादुत्तरतोऽभिप्रयायी उत्तरतोऽभिप्रयायी जयति उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वसूनाम् वसूनाम् भागः भागोऽसि असीति इति पुरस्ताद् उपदधाति दधाति यज्ञमुखम् यज्ञमुखम् वै यज्ञमुखमिति यज्ञमुखम् वै वसवः वसवो यज्ञमुखम् यज्ञमुखम् रुद्राः यज्ञमुखमिति यज्ञमुखम् रुद्रा यज्ञमुखम् यज्ञमुखम् चतुर्विंशः यज्ञमुखमिति यज्ञमुखम् चतुर्विंशो यज्ञमुखम्
चतुर्विपुंश इति चतुः विपुंशः यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद्वि वियातयति आदित्यानाम् भागः भागोऽसि असीति इति दक्षिणतः दक्षिणतोऽन्नम् अन्नम् वै वा आदित्याः आदित्या अन्नम् अन्नम् मरुतः मरुतोऽन्नम् अन्नमेवाः गर्भा अन्नम् अन्नम् पञ्चविपुंसः पञ्चविपुंसोऽन्नम् पञ्चविपुंस इति पञ्चविपुंसः अन्नमेव एव दक्षिणतः दक्षिणतो धत्ते धत्ते तस्मात् दक्षिणेन दक्षिणेनान्नम् अन्नमद्यते अद्यते अदित्यै भागः भागोऽसि असीति इति पश्चात् प्रतिष्ठा प्रतिष्ठा वै प्रतिष्ठेति प्रतिष्ठा वा अदितिः अदितिः प्रतिष्ठा प्रतिष्ठा पूषा प्रतिष्ठेति प्रतिष्ठा पूषा प्रतिष्ठा प्रतिष्ठा त्रिणवः प्रतिष्ठेति प्रतिष्ठा त्रिणवः प्रतिष्ठित्यै त्रिणव इति त्रिणवः प्रतिष्ठित्यै देवस्य प्रतिष्ठित्या इति प्रतिष्ठित्यै देवस्य सवितुः सवितुस्भागः भागोऽसि असीति इत्युत्तरतः उत्तरतो ब्रह्म उत्तरत इत्युत्तरतः ब्रह्म वै देवः देवः सविता सविता ब्रह्म ब्रह्म बृहस्पतिः बृहस्पतिर्ब्रह्म ब्रह्म चतुष्टोमः चतुष्टोमो ब्रह्मवर्चसम् चतुष्टोम इति चतुः स्तोमः ब्रह्मवर्चसमेव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एवोत्तरतः उत्तरतो धत्ते उत्तरत इत्युत्तरतः धत्ते तस्मादर्थः उत्तरोऽर्थः उत्तर इत्युत्तरः अर्थो ब्रह्मवर्चसितरः ब्रह्मवर्चसितरः सावित्रवती ब्रह्मवर्चसितर इति ब्रह्मवर्चसी परः सावित्रवती भवति सावित्रवतीति सावित्रवती भवति प्रसूत्यै तस्मात् प्रसूत्या इति प्रसूत्यै तस्मात् ब्राह्मणानामुदीची शनिः प्रसूता प्रसूता भर्त्रः प्रसूतेति प्रसूताः धर्त्रश्चतुष्टोमः चतुष्टोम इति चतुः स्तोमः इति पुरस्तादुपदधाति दधाति यज्ञमुखम् वै यज्ञमुखमिति यज्ञमुखम् वै धर्त्रः धर्त्रो यज्ञमुखम् चतुष्टोमः यज्ञमुखमिति यज्ञमुखम् चतुष्टोमो यज्ञमुखम् चतुष्टोम इति चतुः स्तोमः यज्ञमुखमेव यज्ञमुखमिति यज्ञमुखम्
एव पुरस्तात् पुरस्ताद्वि वियादयति यादयति यावानां भागः भागोऽसि असीति इति दक्षिणतः दक्षिणतो मासाः मासा वै यावाः यावा अर्धमासाः अर्धमासा अयावाः अर्धमासा इत्यर्धमासाः अयावास्तस्मात् तस्मात् दक्षिणावृतः दक्षिणावृतो मासाः दक्षिणावृत इति दक्षिणा आवृतः मासा अन्नं वै यावाः यावा अन्नं प्रजाः प्रजा प्रजा इति प्रजाः अन्नमेव एव दक्षिणतः दक्षिणतो दद्दे तस्मात् अन्नमद्यते ऋभूणां भागः भागोऽसि असीति इति पश्चात् प्रतिष्ठित्यै विभक्तः प्रतिष्ठित्या इति प्रतिष्ठित्यै विभक्तोऽष्टाचत्वारिपुंसः विभक्त इति विभक्तः अष्टाचत्वारिपुंस इति अष्टाचत्वारिपुंस इत्यष्टाचत्वारिपुंसः इत्युत्तरतः उत्तरतो नयोः उत्तरत इत्युत्तरतः अनयोर्लोकयोः लोकयोः सवीर्यत्वाय तस्मात् सवीर्यत्वायेति सवीर्यत्वाय तस्मादिमौ लोकौ समावद्वीर्यौ यस्य समावद्वीर्यामिति समावद्वीर्यौ यस्य मुख्यवती पुरस्तात् मुख्यवतीरिति मुख्यवतीः पुरस्तादुपधीयन्ते मुख्यः उपधीयन्त इत्युपधीयन्ते मुख्य एव भवति भवत्या अस्य मुख्यो जायते अन्नवतीर्दक्षिणतः अन्नवतीरित्यन्नवतीः दक्षिणतोऽपि अत्यन्नम् अन्नमा अस्यान्नादः अन्नादो जायते अन्नाद इत्यन्नादः जायते यस्य प्रतिष्ठावतीः पश्चात् प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रत्येव तिष्ठति यस्य ओजस्वतीरुत्तरतः उत्तरत ओजस्वी उत्तरत इत्युत्तरतः ओजस्व्येव भवति भवत्या अस्य ओजस्वी जायते सः अर्को वै वा एषः एष यदग्निः तस्यैषत् एतदेव
एव स्तोत्रम् स्तोत्रमेतत् एतच्छस्त्रम् शस्त्रम् यत् यदेषा एषा विधा विधा विधीयते विधेयविधा विधीयतेऽर्के विधीयत इति विधीयते अर्क एव तत् तदर्क्यम् अर्क्यमनु विधीयते धीयतेऽपि अत्यन्नम् अन्नमा अस्यान्नादः अन्नादो जायते अन्नाद इत्यन्नादः जायते यस्यैषा एषा विधा विधा विधीयते विधेयविधा विधीयते यः विधीयत इति विधीयते यवो उच चैनाम् एवं वेद सृष्टिः उपदधाति दधाति यथा सृष्टमेव यथा सृष्टमिति यथा सृष्टम् एवाव अवरुन्धे रुन्धेन न वै वा इदम् दिवा न नग्दमासीत् अव्यावृत्तम् ते अव्यावृत्तमित्यवि आवृत्तम् ते देवाः एताव्युष्टिः युष्टिरपश्यन् युष्टिरिति उष्टिः अपश्यन्ताः ता उपादधत अदधत ततः ततो वै वा इदम् योच्छद् औच्छद्यस्य यस्यैताः एता उपधीयन्ते उपधीयन्त इत्युपधीयन्ते एवास्मै अस्मावुच्छति अथो दमः अथो इत्यथो तमयेव अपहते हरमिति हरे अक्षे जातान् प्रणुद नुदानः न सवद्मानिति पुरस्तादुपदधाति दधाति जातानेव भ्रातृव्यान् प्रणुदते नुदते सहसा जातानिति जनिष्यमानानेव प्रतिनुदते चतुश्चत्वारिगुंशः चतुश्चत्वारिगुंश इति चतुश्चत्वारिगुंशः सोम इति दक्षिणतो ब्रह्मवर्चसम् वै ब्रह्मवर्चसमिति ब्रह्मवर्चसम् वै चतुश्चत्वारिगुंशो ब्रह्मवर्चसम् चतुश्चत्वारिगुंश इति चतुश्चत्वारिगुंशः ब्रह्मवर्चसमेव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतो
धत्ते तस्मात् दक्षिणः दक्षिणोऽर्धः अर्धो ब्रह्मवर्चसितरः ब्रह्मवर्चसितरः षोडशः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः षोडशः सोमः सोम इति इत्युत्तरतः उत्तरत ओजः उत्तरत इत्युत्तरतः ओजो वै षोडशः षोडश ओजः ओज एवोत्तरतः उत्तरतो धत्ते उत्तरत इत्युत्तरतः धत्ते तस्मादुत्तरतोऽभिप्रयाली हरिः ॐ श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् Now